शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। निधाय हृद्विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः अखिलागमसञ्चार श्रीकृष्णाख्यं परं महः ध्यात्वा गोवर्धनसुधीस्तनुते न्यायबोधिनीम्। एतावत्पर्यन्तं यथार्थ अयथार्थानुभवस्य लक्षणं निष्कृष्टस्य च लक्षणस्य प्रयोजनं किमिति च ज्ञातम्। इतः परम् अग्रे गच्छामः। यथार्थानुभवश्चतुर्विधः प्रत्यक्षानुमित्युपमिति शाब्दभेदात् तत्करणमपि चतुर्विधं प्रत्यक्षानुमानोपमानशब्दभेदात् इति। इदानीम् एवं वक्तुं शक्यते that we have come to the core of the text. तत्र आत्मसदृशः ग्रन्थः इतः प्रभृति अस्य ग्रन्थस्य इति वक्तुं शक्यते। किमर्थमिति चेत् इतः परं प्रमाणानां प्रमाणानाम् एवं प्रमाकरणानां च तत्र निरूपणं क्रियते। तथा च कति प्रमाणानि अंगीक्रियन्ते इति इत्यत्र एकैकस्मिन् दर्शने एकैकरीतिरस्ति। यथा आस्तिकदर्शनेषु चेत् इदानीं नैयायिकैः चतुर्विधप्रमाणानि अंगीक्रियन्ते, वैशेषिकैस्तु त्रिविधान्येव प्रमाणानि। अग्रे इतः परं सांख्ययोगादय तावत् अतिरिक्तान्यपि चतुर् पञ्च केचन षट् सप्त इत्येवं रीत्या गच्छति तत्र संख्या। प्रकृतं तावत् अस्माकम् अपेक्षितं किमित्युक्तौ प्रकृतग्रन्थे तु चत्वारि एव प्रमाणानि इति न्यायमतमलम् अवलम्ब्यैव निरूपणं क्रियते। वैशेषिकमतम् अत्र अस्यैव व्याख्यानभूते दीपिकाख्य ग्रन्थे वैशेषिकमतं खण्ड्यते च तत्रैव। अत एव आदौ अपि उक्तम् अयं ग्रन्थः न्यायवैशेषिकयोः समाहारात्मकः इति। तर्हि अत्र यथार्थ अनुभवस्य निरूपणं कृतं, तर्हि तस्य इदानीं विभागः क्रियते। यथार्थानुभवः कतिविधः इति चेत् यथार्थानुभवः चतुर्विधः इत्युच्यते। प्रत्यक्षम् अनुमितिः उपमितिः शाब्दम् इति। तथा च प्रत्यक्षम् इति तु ज्ञायते, तत्र इन्द्रियेण चायमानं प्रत्यक्षं भवति। अनुमितिः तावत् इन्फरेन्स् इति उच्यते साधारणं नाम आङ्ग्लभाषया इन्फरेन्स् इत्युच्यते। इदं च अनुमानेन तत् व्याप्तिज्ञानं वा परामर्शो वा भवतु, अनुमानेन यद् ज्ञानं जायते सा अनुमितिर्भवति। उपमानेन यद् ज्ञानं जायते सा उपमितिः। शब्दज्ञानेन यद् ज्ञानं जायते तद्भवति शाब्दम् इति अथवा शाब्दबोधः इति तदेव उच्यते। तथा च तदेव उच्यते प्रत्यक्ष अनुमिति प्रत्यक्षानुमित्युपमिति शाब्दभेदात् तत्करणमपि चतुर्विधं। तत्करणं नाम एतेषां चतुर्णामपि करणं। कारणम् अनयोः कश्चन भेदः अस्ति। करणं किञ्चित् इतोपि विशिष्टं कारणं करणमिति वक्तुं शक्यते। मुख्यं कारणं तत्र करणमिति वक्तुं शक्यते। तस्य लक्षणादिकं तु अग्रे भविष्यति एव। तथा च एतेषां चतुर्णामपि कारणमपि चतुर्विधं, नाम प्रत्येकस्यापि यथार्थानुभव प्रभेदस्य एकैकं कारणमस्ति। तद्यथा पूर्वोक्तरीत्या प्रत्यक्षानुमानोपमान शब्दभेदात् इति। प्रत्यक्षं नाम पुनः इन्द्रियमेव प्रत्यक्षं। तथा च अत्र प्रमाणं प्रमा उभयोः अपि प्रत्यक्षमिति संज्ञा भवति। तथा इति अत्र विशेषः प्रत्यक्षानुमानोपमान शब्दभेदात् इति। अत्र यद्यपि शब्दः इति परिगणितः प्रमाणत्वेन, तथापि तत् शब्दज्ञानमित्येव अन्ते पर्यवस्यति, सिद्धान्तीक्रियते। तत्र शब्दमात्रं नापेक्षते, किन्तु शब्दस्य ज्ञानमेव अपेक्षते इति। तथा च अत्र एवमपि प्रभेदः अत्र पुनः कश्चन विभागः क्रियते। यथा वा पदार्थाः भाव अभावभेदेन द्विविधाः इत्यपि प्रभेदः नाम तत्र विभागः वक्तुं शक्यते। तद्वत् अत्रापि
ज्ञान ज्ञान अकरणक ज्ञानकरणक प्रभेदेनापि अनुभवस्य प्रत्यक्षानुमित्युपमिति शाब्दानां यथार्थानुभव प्रभेदानां पुनर्विभागः शक्यते। यथा वा ज्ञानमेव करणं येषां तानि भवन्ति ज्ञानकरणकानि, तद्भिन्नं यस्य तावत् ज्ञानं करणं न तत् ज्ञान अकरणकं भवति। यथा प्रत्यक्षस्य कारणम् इन्द्रियमेव, न तु इन्द्रियस्य ज्ञानं। तत्र इन्द्रियस्य स्वरूपतः सत्ता तत्र अपेक्षते, तथा च स्वरूपतः इन्द्रियमेव तत्र कारणं भवति, न तु इन्द्रियस्य ज्ञानम्। अतः इन्द्रियेण जायमानं ज्ञानं यदस्ति तत् ज्ञान अकरणकं ज्ञानं भवति। अन्यत् अनुमितिर्वा भवतु उपमितिर्वा भवतु शाब्दबोधो वा भवतु ज्ञानेनैव यत्किञ्चित् ज्ञानेनैव जायते इत्यतः तत्र ज्ञानमेव करणं भवति इत्यतः ज्ञानकरणकानि तानि ज्ञानानि भवन्ति। यतः अनुमानं नाम किं ज्ञानं, परामर्शो वा भवतु व्याप्तिज्ञानं वा भवतु ज्ञानमेव, उपमानमपि सादृश्यज्ञानमेव, अनन्तरं शब्दज्ञानमेव तत्र शाब्दबोधं प्रति कारणम् इत्युक्तं। तथा च ज्ञानान्येव तत्र करणानि भवन्ति इत्यतः ज्ञानकरणकानि तानि भवन्ति, ज्ञानानि भवन्ति इति तत्रापि पुनः कश्चन विशेषः अवगन्तव्यः। तदेव न्यायबोधिन्याम् उच्यते यथार्थानुभवं विभजते यथार्थानुभव इति तत्करणमिति फलीभूतप्रत्यक्षादिकरणमित्यर्थः। तत्करणं नाम प्रत्यक्षादिकरणं, तत्रापि फलीभूतत्वं नाम किमपि नास्ति, फलं नाम कार्यं, फलीभूतत्वं नाम कार्यताश्रयः इत्याशयः। कार्यताश्रय प्रत्यक्षादिकरणम् इत्यर्थः। इदानीं करणम् इत्यागतं खलु, तत्करणमपि चतुर्विधमिति। तर्हि करणं नाम किम् इति जिज्ञासा भवति। अत एव उच्यते असाधारणकारणं करणम्, असाधारणं कारणं करणम् इत्युच्यते। नाम साधारणं सर्वस्यापि कार्यस्य किञ्चित् साधारणं कारणम् असाधारणं कारणं च भवति। प्रकृते तत् किमिति पश्यामः। प्रत्यक्षादि चतुर्विध प्रमाणानां प्रमाकरणत्वं सामान्यलक्षणम्, एकैक प्रमाणलक्षणं तु वक्ष्यते। तर्हि भवतु इदानीं पुनः सामान्यलक्षणम् इत्युच्यते। केषां? प्रत्यक्ष अनुमान उपमान शाब्दान, प्रत्यक्ष अनुमान उपमान शब्दानां अथवा शब्दज्ञानानां सामान्यं लक्षणं किम् इति चेत् प्रमाकरणत्वम् इति। तथा च प्रत्यक्ष अनुमिति उपमिति शाब्दबोधानां प्रमा इति संज्ञा, यतः यथार्थानुभवस्यैव खलु प्रभेदः इति कृत्वा प्रमा इति संज्ञा भवति। तत्करणं प्रमाणं, तथा च प्रमीयते अनेन इति प्रमाणमिति प्रमाकरणानां व्युत्पत्तिः, अतः तानि प्रमाणानि इत्युच्यन्ते। प्रमीयते इति प्रमाणम् इत्यपि वक्तुं शक्यते। तथा च तानि च प्रमाशब्देन प्रसिद्धानि। वस्तुगत्या प्रमाणशब्दः कार्ये करणे उभयत्रापि प्रयोक्तुं शक्यते। तथापि बुद्धिवैशद्यार्थं स्पष्टार्थं च कार्यस्य प्रमाशब्देन प्रयोगः, करणस्य प्रमाणशब्देन प्रयोगः क्रियते। तर्हि अन्तितो गत्वा किमागतम् इत्युक्तौ प्रत्यक्ष अनुमान उपमान शब्दानां प्रमाकरणत्वं यत्कि नाम प्रमां प्रति करणत्वं, प्रमानिरूपितं करणत्वम् इदमेव साधारणं लक्षणम्। प्रमा नाम प्रत्यक्षम् अनुमितिः उपमितिः शाब्दबोधः चतुर्विधः अपि प्रमा इत्यस्य इत्येव तेषामपि संज्ञा भवति। अतः तत्करणत्वम् इति इदम् एतेषां सामान्यं लक्षणम्। एकैक प्रमाणं लक्षणं तु वक्ष्यते इति स एव ग्रन्थः अत्र प्रकृते अग्रे बहु विस्तृशः उच्यते। प्रमालक्षणं तत्करणस्य लक्षणं किं, प्रमायाः अत्र पुनः किं स्वरूपम् इत्येवं रीत्या अग्रे तस्यैव निरूपणं भवति। प्रत्यक्षज्ञानेत्यादिना प्रत्यक्षज्ञानेत्यादिना अग्रे वक्ष्यति। प्रत्यक्ष भवतु करणं विभजते चतुर्विधमिति, तत् करणमपि चतुर्विधं प्रत्यक्षानुमानोपमान शब्दभेदात् करणलक्षणमाह असाधारणकारणमिति। असाधारणकारणं करणम् इत्युक्तम्। सर्वस्यापि कार्यस्य किञ्चित् साधारणं कारणं किञ्चित् असाधारणं कारणं भवति। तावता नालं प्रकृते किञ्चित् इतोपि अत्र अग्रे विशेषणं देयमिति धिया
अग्रे पुनः किञ्चिदिव विस्तरशः वक्ष्यति व्यापारवदसाधारणकारणं करणमित्यर्थः इति। व्यापारवदसाधारणकारणं करणं तथा च व्यापारवत्वे सति असाधारणकारणत्वम् इदं करणस्य लक्षणं भवति। व्यापारवत्वम् इदानीं व्यापारः इति अत्र पारिभाषिकः व्यापारः न यः कश्चन व्यापारः नाम न अत्र बिजनेस् इत्यर्थो वा केवलं क्रिया एक्शन अथवा मूवमेंट इति नार्थः। अत्र व्यापारशब्दः पारिभाषिकः एव भवति। तस्य स्वरूपं किमित्यपि मया किञ्चित् उच्यते अत्र। तथा च व्यापारः कश्चिदस्ति तादृशव्यापारविशिष्टः भवेत् अथ च असाधारणकारणमपि भवेत्। तर्हि अस्माभिः अत्र नूतनतया किं ज्ञातव्यम् इति चेत् व्यापारो नाम कः, असाधारणकारणत्वं च कीदृशम् इति ज्ञातव्यम्। तत्र व्यापारः कः भवति तस्य किञ्चित् लक्षणम् उच्यते। तज्जन्यत्वे सति तज्जन्यजनकत्वं व्यापारत्वम् इति। तज्जन्यत्वे सति तज्जन्यजनकत्वम् इत्युच्यते। तत्र यथा इदानीं दण्डेन घटः जायते इत्युच्यते, नाम दण्डः अपि घटं प्रति कारणम् इत्युच्यते। तर्हि दण्डेन कथं घटः जायते इत्युक्तौ न हि साक्षात् दण्डेन किञ्चित् तत्र क्रियते, किन्तु तत्र दण्डेन चक्रस्य भ्रमणं क्रियते। तादृश चक्रे नाम यदा भ्रमणं भवति तदा चक्रे विद्यमानस्य मृदः तत्र मृदः अपि भ्रमणं भवति इत्यतः कपालादीनां निर्माणं सम्भवति, सुकरञ्च भवति इत्यतः तत्र दण्डस्य कारणत्वम् एवं रीत्या अस्ति। तर्हि तत्र दण्डेन कश्चन व्यापारः भवति। तस्य कः आशयः इत्युक्तौ दण्डेन घटः जायते, अतः दण्डजन्यत्वम् अथवा घटः जायते इति भवतु, प्रकृते तु भ्रमणादिव्यापारः भ्रमणादीनां व्यापारत्वम् अस्ति। नाम भ्रमणादौ चक्रभ्रमणे अथवा भ्रमणादिभिः मास्तु भ्रमणमित्येव स्वीकुर्मः, चक्रभ्रमणं स्वीकुर्मः। चक्रभ्रमणे व्यापारत्वमिदम् अस्ति वा इति चिन्तनीयम्। किमित्युक्तं तज्जन्यत्वे सति तज्जन्यजनकत्वं तथा च दण्डजन्यत्वे सति दण्डजन्यघटजनकत्वम् इदं चक्रभ्रमणे अस्ति। किमर्थं? दण्डेन घटो जायते, एवं दण्डेन घटो जायते तादृशघटस्योत्पत्तौ अपि क्षम्यतां दण्डेन चक्रभ्रमणं जायते, अतः तज्जन्यत्वं भ्रमणे आगतं। यतः दण्डेनैव खलु चक्रस्य भ्रमणं क्रियते, तथा च दण्डेन चक्रभ्रमणं जायते, एवमेव दण्डेन घटोऽपि जायते परम्परया। तादृशघटस्य जनकं किं भवति इत्युक्तौ घटस्य जनकं भवति पुनः भ्रमणम् इत्यतः तज्जन्यत्वे सति तज्जन्यजनकत्वम् इदं द्वयमपि तत्र चक्रभ्रमणे आगतम् इत्यतः तथा च दण्डेन चक्रभ्रमणं जायते, एवमेव दण्डजन्यघटजनकत्वमपि चक्रभ्रमणे अस्ति इत्यतः तत्र भ्रमणं तत्र व्यापारः चक्रभ्रमणं तत्र व्यापारः भवति। तादृशव्यापारवत्वं व्यापारविशिष्टः दण्डः भवति इत्यतः व्यापारवत्वं दण्डे आगतम् इदानीं। तथा च व्यापारवत्वम् इत्यंशः जातः। अग्रे किमस्ति? असाधारणकारणत्वम् इत्युच्यते। व्यापारवदसाधारणकारणं करणम्। असाधारणकारणत्वं नाम किम्? आदौ असाधारणकारणत्वं नाम किम् इति ज्ञातुं ततः प्राक्, ज्ञानात् प्राक् साधारणकारणत्वं नाम किम् इति ज्ञातव्यम्। सर्वस्यापि कारणस्य, सर्वस्यापि कार्यस्य यत् अनुगतं कारणं भवति, सर्वस्यापि नाम इदं तत् इति नास्ति प्रभेदः। तत्र यत् उत्पद्यमानं प्रति यत् कारणं भवति तत् साधारणकारणम्। इदानीं पश्यन्तु, यत्किञ्चित् कार्यम् उत्पद्यमानं यत्किञ्चित् समये नाम काले उत्पद्यते, यदा कदाचित् उत्पद्यते, नाम कदा उत्पद्यते इत्यपि अस्ति, कुत्र उत्पद्यते इत्यपि भवति। एवमेव अन्यत् द्वयम् अपि कारणम् अत्र उच्यते। अतः काल ईश्वर अदृष्ट दिशां तत्र
साधारणकारणत्वम् उच्यते, कार्यमात्रं प्रति साधारणकारणत्वम् उच्यते। तर्हि पश्यन्तु, कालस्तु सर्वदा अस्ति, नाम सर्वदा अस्ति इत्यस्य कः आशयः? यदा कदापि वा कार्यम् उत्पद्यते तदा कालस्तु कालस्य प्रभेदः कश्चन अस्ति एव। एवमेव यस्यां कवा कस्याञ्चित् दिश्येव कालः कार्यम् उत्पद्यते, अतः दिक्कागतम्। अनन्तरं यत्कार्यं यददृष्टाधीनं तदुपभोगं साक्षात् परम्परया वा जनयत्येव इति उच्यते। तथा च अदृष्टाधीनं सर्वं कार्यम् इति शास्त्रसिद्धान्तः भवति। तथा च इदानीं यत्किञ्चित् कार्यम् उत्पद्यमानं कार्यं प्रति यस्य कस्याप्यदृष्टं तत्र कारणं भवति। यतः उत्पन्नं तत् कार्यं सुखं वा दुःखं वा जनयति, द्वयमस्ति। तथा च इदानीं घटः उत्पद्यते चेत् घटेन भवतां किञ्चित् प्रयोजनं भवति चेत् तेन सुखम् अनुभूयते। तर्हि किमर्थं तद् सः घटः उत्पन्नः इत्युक्तौ भवतां प्रयोजनाय, भवतां किञ्चित् कार्यं सम्पादयितुम् इत्यतः तर्हि तेन भवता किञ्चित् प्रयोजनम् अनुभूयते। तर्हि तत् किं जातं? सुखरूपेण तस्य पर्यवसानं जातं। तर्हि सुखं प्रति किं कारणम् इति चेत् अदृष्टं पुण्यं तत्र कारणं भवति। अथवा कदाचित् घटेन व्रणः जातः, नाम घटः आगत्य उपरि शिरस्युपरि पतितः, तर्हि तेन दुःखं जातं। तर्हि किं भवति? तत्र घटेन दुःखमेव जातं, तेन घटेन कदाचित् सुखं जातम्, अनन्तरं दुःखमपि जातं। तर्हि तदपि एकं कार्यमेव। अतः तं प्रति किं कारणं भवेत्? किञ्चित् भवदीयं पापं कारणं भवेत्। इत्येवं रूपेण यत्किञ्चित् स्वीकुर्वन्तु, यत्किञ्चिदपि इदानीम् अस्माभिः यद्यत् उपयुज्यते वस्तु, तत्सर्वमपि वस्तु अस्माकं सुखं वा जनयति दुःखं वा जनयति, प्रयोजनं किञ्चित् साधयति अथवा किञ्चित् क्लेशं वा जनयति। तर्हि तत्र प्रयोजनं साधयति इत्युक्तौ तत्र भवदीयं पुण्यं कारणं स्यात्, किञ्चित् क्लेशं जनयति इत्युक्तौ भवदीयं पापं कारणं स्यात् इत्यपि शास्त्रसिद्धान्तो भवति। अतः यद्यदुत्पद्यमानं सर्वमपि कार्यम् अस्माकम् अदृष्टाधीनम् इत्येव उच्यते। अतः अदृष्टम् इत्यपि तत्र कारणं भवति। एवं ईश्वरः सर्वस्यापि कारणम् इत्युच्यते। अतः ईश्वरः सर्वत्र सः अस्ति, सर्वज्ञः इत्युच्यते। एवं भवता भवदीय पापपुण्ययोः फलम् अनुभूयते वा न वा इत्यपि तदेव तस्य ईशित्वं नाम। भवता भवदीय पापपुण्ययोः फलम् अनुभूयते वा न वा इति सः तत्र राजवत् स्थित्वा पश्यति, तावदेव करोति ईश्वरः। तर्हि सः सर्वत्राप्यस्ति, सर्वदाप्यस्ति। अतः ईश्वरोऽपि तत्र कारणं भवति। इत्येवं रूपेण काल ईश्वर अदृष्टदिशां कार्यसामान्यं प्रति कारणत्वम् अङ्गीक्रियते इत्यतः तेषां साधारणकारणत्वम् अस्ति। तर्हि साधारणकारणत्वस्य निष्कृष्टं स्वरूपम् इति उच्यते कार्यत्वावच्छिन्न कार्यतानिरूपितकारणता। किं? कार्यत्वावच्छिन्न कार्यनिरूपितकारणता। तस्य कः आशयः इत्युक्तौ कार्यत्वेन रूपेण कार्यं प्रति कारणम् इत्यर्थः। कार्यत्वेन रूपेण नाम इदानीं घटे बहवः धर्माः भवन्ति। यथा घटे घटत्वं, घटः द्रव्यमित्यतः द्रव्यत्वम्, एवं घटः कार्यमित्यतः कार्यत्वम्, एवमेव घटः कारणमपि भवति। घटः घटगतरूपं प्रति कारणमपि भवति। अतः घटे कारणत्वमपि विद्यते। इत्येवं रूपेण बहवः धर्माः घटे भवन्ति। इदानीं मया कार्यत्वधर्मः यदि पुरस्कृत्य घटस्य चिन्तनं क्रियते तर्हि सः घटः न भवति, किन्तु कार्यमेव भवति। यदि कारणत्वधर्मपुरस्कारेण घटस्य किञ्चित् विचारं कुर्मश्चेत् तर्हि तत् कारणमेव भवति, घटो न भवति। यदि घटस्य घटत्वे पुरस्कारेण धर्मपुरस्कारेण किञ्चित् कश्चन विचारः क्रियते तदानीमेव सः घटः इति व्यपदिश्यते। यदि द्रव्यत्वधर्मपुरस्कारेण चेत् द्रव्यमिति व्यपदिश्यते। इत्येवं रूपेण अत्र कार्यतावच्छेदकधर्म निर्णयेन एवं भवति पर्यवसानं तस्य। तद् द्रव्यं घटः कार्यं कारणम् इति व्यपदेशः किम् आधारेण क्रियते इत्युक्तौ घटे विद्यमान तत्तद् धर्मपुरस्कारेण क्रियते। अतः यदा घटः कार्यं भवति तर्हि कार्यं प्रति किं कारणम् इत्युक्तौ एतत् चतुष्टयं कालेश्वरादृष्टदिशः इति एताः तत्र कारणानि भवन्ति इति वक्तुं शक्यते। साधारणकारणत्वम् अवगतं वा? तत्र कश्चन सन्देहः अस्ति वा? अवगतम्।
हा इदानीम् असाधारणकारणत्वं नाम किम् इति तथा च कार्यतानिरूपितकारणता इति साधारणकारणत्वं कार्यत्व अतिरिक्तधर्मावच्छिन्नकार्यतानिरूपितकारणता इति असाधारणकारणत्वं कार्यत्व अतिरिक्तः यः धर्मः नाम कार्यत्वापेक्षया भिन्नः यः धर्मः तादृशधर्मपुरस्कारेण सः धर्मः यदा वा कार्यतावच्छेदको भवति तदा यत् कारणं तत् भवति असाधारणं कारणं तथा च घटत्वम् अस्ति घटत्वं कार्यत्व अतिरिक्तः धर्मः अतः कार्यत्व अतिरिक्त घटत्वावच्छिन्न कार्यता निरूपिता कारणता इदं कालेश्वरादृष्टदिशां नास्ति किन्तु दण्डकपालादीनामेव अस्ति इत्यतः अत्र असाधारणकारणत्वं नाम इदमस्ति तथा च व्यापारः नाम कः व्यापारवत्वं नाम किम् इति ज्ञातम् अनन्तरं साधारणकारणत्वं नाम किं ततः विलक्षणं यद् असाधारणकारणत्वं नाम किम् इत्यपि ज्ञातं तथा च इदमाहत्य व्यापारवत्वे सति असाधारणकारणत्वं करणं यद् व्यापारवान् व्यापारवत् अथ च असाधारणकारणं तत् करणमिति व्यपदिश्यते तर्हि प्रत्यक्ष अनुमिति उपमिति शाब्दानां किम् असाधारण व्याकरणं भवति प्रत्यक्ष अनुमान उपमान शब्दाः अथवा शब्दज्ञानानि वा तत्र करणानि भवन्ति इत्युच्यते तर्हि सर्वत्रापि इदमस्ति वा न वा इति अस्माभिः चिन्तनीयम् अग्रे तदेव उच्यते असाधारणकारणत्वञ्च कार्यत्व अतिरिक्त धर्मावच्छिन्न कार्यतानिरूपित कारणताशालित्वं कार्यत्वातिरिक्त धर्मावच्छिन्न कार्यत्व अतिरिक्तो यो धर्मः तादृश धर्मावच्छिन्नाया कार्यता तादृश कार्यता निरूपित कारणता शालित्वं नाम कारणताश्रयत्वम् इत्युच्यते यथा दण्डादेः घटादिकं प्रति असाधारणत्वं दण्डादेः घटादिकार्यं प्रति असाधारणकारणत्वं नाम असाधारणकारणत्वं कार्यत्वातिरिक्तः घटत्वरूपो धर्मः तदवच्छिन्न कार्यता निरूपित कारणता दण्डे अतः घटं प्रति दण्डः असाधारण कारणम् तर्हि तत्र व्यापारः नाम कः इति चेदुच्यते भ्रम्यादिरूप व्यापारवत्वाच्च कारणं भ्रम्यादिः नाम चक्रभ्रमणम् इत्याशयः भ्रम्यादिरूप व्यापारवत्वाच्च कारणम् इति तर्हि असाधारणकारणत्वं नाम किम् इत्यागतं तर्हि झटिति भवति आशंका साधारणकारणत्वं नाम किम् इति एतः निरूपयति साधारणकारणत्वञ्च कार्यत्वावच्छिन्न कार्यता निरूपित कारणता शालित्वं यथा ईश्वरादृष्टादेः आदिशब्देन दिक्का किं दृष्टादेः कालदिशोः ग्रहणं तत्र कर्तव्यम् ईश्वरादृष्टादेः कार्यत्वावच्छिन्नं प्रत्येव कारणत्वात् साधारणकारणत्वम् इति उच्यते जातम् इदानीम् एतावत्पर्यन्तं करणत्वं नाम किम् इति जातं तर्हि करणलक्षणे व्यापारवत्वे सति असाधारणकारणत्वम् इत्युक्तं तर्हि असाधारणकारणत्वं नाम अस्माभिः वस्तुगत्या कार्यतावच्छेदकधर्मे वैलक्षण्यं दृष्टं यत् कार्यत्वावच्छिन्नकार्यता कार्यत्व अतिरिक्तधर्मावच्छिन्नकार्यता इति प्रभेदः दृष्टः किन्तु कारणता नाम किम् इति अस्माभिः एतावत्पर्यन्तं न ज्ञातम् अतः असाधारणकारणं करणमित्यस्ति अतः कारणं नाम किम् करणलक्षणे प्रविष्टस्य कारणस्य जिज्ञासा भवति इत्यतः तत्र कारणस्य लक्षणं वक्ष्यति कार्यनियतपूर्ववृत्तिकारणं कार्यनियतत्वे सति कार्यपूर्वक्षणवृत्तित्वम् इति लक्षणं पर्यवसति नियतत्वं नाम किम् इति चेत् व्यापकत्वम् इति प्रकृते स्वीकर्तव्यं तथा च कार्यव्यापकत्वे सति कार्यपूर्वक्षणवृत्तित्वम् इत्यर्थः पर्यवस्यति तथा च कार्यव्यापकत्वे सति कार्यनियत पूर्वक्षणवृत्तित्वं तदेव एकवारम् अत्रापि पश्यामः कथमस्ति कार्यनियतपूर्ववृत्तिकारणं कार्यनियतेति कार्यं प्रति नियतत्वे सति पूर्ववृत्तित्वं कारणत्वं कार्यं प्रति नियतत्वे सति पूर्ववृत्तित्वं तर्हि नियतत्वे सति नियतत्वं नाम किं तथा च अवश्यं नाम अवश्यं यत् कार्यस्य उत्पत्तेः प्राक्षणे नियमेन नाम अव्यभिचरिततया इत्यप्युच्यते इदमेव
अव्यभिचरिततया नाम कदापि नाम तथा च यद् विना कार्यस्य उत्पत्तेः प्राक्षणे यस्य सत्ता विना अथवा यस्य अस्तित्वं विना कार्यमेव नोत्पद्यते तत् कारणं भवति। इदमेव नियतपूर्ववृत्तित्वमित्येन अभिमतम्। तर्हि व्यापकत्वं नाम किम् इति चेत् तस्य लक्षणं भवति तदधिकरणवृत्ति अत्यन्ताभाव अप्रतियोगित्वम्। तदधिकरणवृत्ति अत्यन्ताभाव अप्रतियोगित्वम् इति एतावत् इदानीं तावता ज्ञातं चेदलं। तथा च वह्निधूमस्थले तावत् धूमः व्याप्यः वह्निः व्यापकः। यत्र यत्र धूमः तत्र वह्निरित्यस्ति। तथा च धूमाधिकरणे महानसादौ किं वह्नेः अभावः सम्भवति वा वह्निर्नास्ति इत्यभावः सम्भवति वा न सम्भवति। अतः धूमाधिकरणवृत्तिः यः अत्यन्ताभावः न हि वह्निर्नास्ति इत्यत्यन्ताभावः, किन्तु कस्य अत्यन्ताभावः अस्ति यस्य कस्यापि अन्यस्य उदासीनस्य पदार्थस्य अभावः। तर्हि घटादिकं नास्ति इति चिन्तयामः। तर्हि घटो नास्ति इत्यभावः धूमाधिकरणमहानसादौ विद्यमानः। तादृशाभावस्य प्रतियोगी घटादयः अप्रतियोगी च भवति वह्निरित्यतः वह्निः धूमस्य व्यापको भवति। तर्हि प्रकृतेऽपि अस्माभिः दण्डघटस्थले पश्यामश्चेत् घटाधिकरणे नाम घटस्य उत्पत्तेः घटाधिकरणे विद्यमानः यः अत्यन्ताभावः किं दण्डो नास्ति कपालः नास्ति इत्यभावः सम्भवति वा। दण्डं विना कपालं विना वा घटस्योत्पत्तिः सम्भवति वा इति चेत् न सम्भवति। अतः घटाधिकरणे न हि कपालो नास्ति दण्डो नास्ति इत्यभावः सम्भवति, किन्तु उदासीनः कश्चन पदार्थो नास्ति इति तत् प्रतियोगित्वं तत्र पदार्थे अप्रतियोगित्वं च दण्डादौ इत्यतः दण्डादीनां कार्यनियतत्वम् आगच्छति। कार्यव्यापकत्वरूपं नियतत्वम्। एवं दण्ड अव्यवहितप्राक्षणे नियमेन क्षम्यतां घटाव्यवहितप्राक्षणे नियमेन दण्डः विद्यते तथा दण्डस्य घटकारणत्वं सिद्ध्यति। अत्र इदानीं पूर्ववृत्तित्वं नियतत्वम् इति दलद्वयमस्ति। अनयोः अपि पुनः सार्थक्यं किम् इति चिन्त्यते। नियतत्वविशेषणानुपादाने पूर्ववर्तिनो रासभादेरपि कारणत्वं स्यादतो नियतत्वे सति इति विशेषणम् इति। यदि नियतत्वम् इति न निवेश्यते कार्यपूर्ववृत्ति यत् तत् कारणम् इति यद्युच्यते तर्हि किं भवति। कदाचित् रासभः नाम गार्दभः अथवा प्राक्काले तु मृदानयने रासभस्य प्रयोगः क्रियते इत्यतः रासभः प्रकृते गृहीतः। तथा च कदाचित् घटस्य उत्पत्तेः प्राक्षणे रासभः आसीत्। यथा वा दण्डः घटः कपालादिकं तद्वदेव रासभः अपि आसीत्। तर्हि घटपूर्ववृत्तित्वात् रासभः किं घटं प्रति कारणं भवति वा इत्युक्तौ न भवति। किन्तु यदि कार्यपूर्ववृत्तित्वमेव यदि कारणस्य लक्षणं स्यात् तर्हि घटं प्रति रासभस्यापि कारणत्वापत्तिः इत्यतः अत्र नियतत्वम् इति विशेषणं दीयते। नाम नियतत्वं नाम किं पुनः व्यापकत्वं। तथा च यद्यपि घटस्य अधिकरणे एकस्मिन् प्रदेशे रासभः विद्येत तथापि सर्वत्र घटस्याधिकरणे रासभः नास्ति इत्यतः घटाधिकरणे विद्यमानः अभावः रासभस्यात्यन्ताभावः तत् प्रतियोगित्वमेव रासभे अप्रतियोगित्वरूपं व्यापकत्वं रासभे नास्ति इत्यतः रासभे अतिव्याप्तिर्वार्यते इत्यतः नियतत्वं कार्यनियतत्वम् इति विशेषणं देयम् इत्युच्यते। एवं कार्ये अतिव्याप्तिवारणाय पूर्वेति। इदानीं पुनः कार्ये एव अतिव्याप्ति स्वं स्वस्य व्यापकं व्याप्यञ्च इति नियमः अस्ति। स्वं स्वस्य व्यापकं व्याप्यञ्च भवति इति नियमः अस्ति। तथा च इदानीं घटः यत्र अस्ति तत्र घटो अस्ति, घटः यत्र नास्ति तत्र घटो नास्ति। इदं किञ्चित् आदौ यदा श्रूयते किञ्चित् विलक्षणं प्रतिभाति, किन्तु अस्मासु एव यदि अन्वयं कुर्मः अहं यत्र अस्मि अहम् अस्मि, अहं यत्र नास्मि अहं तत्र नास्मि, अहं यत्र नास्मि तत्र अहम् अस्मि वा इत्युक्तौ नास्मि इत्येव समाधानं भवति। तर्हि एवं रीत्या स्वं स्वस्य व्याप्यं व्यापकञ्च भवति। यत्र यत्र अहमस्मि तत्र तत्र अहमस्मि इत्युक्तौ किं व्यापकत्वम् आगतम्। तथा च तद्वदेव कार्यस्य व्यापकं किम् इत्युक्तौ कार्यमेव भवति। कार्यनियतं किं कार्यमेव। यत्र यत्र कार्यमस्ति तत्र किं कार्यं नास्ति वा इति वक्तुं शक्यते न वक्तुं शक्यते। अतः कार्याधिकरणवृत्त्यत्यन्ताभाव अप्रतियोगित्वं कार्ये एव आगतम् इत्यतः कार्ये एव कारणलक्षणं स्यात्।
इदानीं भवतु कार्ये अस्ति चेत् किम् इति चेत् प्रकृते कारणस्य लक्षणम् अस्माभिः विवक्षितम् इत्यतः कारणलक्षणस्य कार्ये अतिव्याप्तिः स्यात् इत्यतः अत्र कार्ये एव अतिव्याप्तिः, अतः तद्वारणार्थं पूर्ववृत्तित्वम् इति निवेश्यते। तथा च कार्यपूर्वक्षणवृत्तित्वं नाम कार्य उत्पत्तिपूर्वक्षणवृत्तित्वम् इत्याशयः। तथा च उत्पत्तेः प्राक्षणे कार्यं तु न सिद्ध्यति, न विद्यते इत्यतः कार्यपूर्वक्षणवृत्तित्वं कार्ये नास्ति इत्यतः कार्ये अतिव्याप्तिर्वार्यते इति एवं रूपेण अत्र कारणस्य लक्षणं निरूपितम्। अस्य इतोपि अग्रे किञ्चिदिव विचारः अस्ति, तत् अग्रिमव्याख्याने पठामः। एतावत्पर्यन्तम् अवगतं वा? किमपि यदि कश्चित् सन्देहः अस्ति चेत् पृच्छन्तु। तर्हि सन्देहः नास्ति इति मन्ये। तर्हि अत्रैव इदं व्याख्यानं समापयामः। अग्रे पुनः अग्रिमस्थिरवासरे पुनः 4 वादने मिलामः। धन्यवादाः, नमस्काराः।